श्रीगुरुभ्यो नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णं वन्दे जगद्गुरुम्। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीवेदव्यासमहर्षिणे नमः। श्रीमद्भगवद्गीताध पञ्चदशोऽध्यायः। पुरुषोत्तमप्राप्तियोगः। श्रीभगवान् उवाच ऊर्ध्वमूलमधःशाखम् अस्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तदोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्रद्धमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिप्रसृता पुराणीं निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसन्धैः गच्छन्तमूढः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतसनातनः मनसाष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीतैतानि संयाति वायुर्गन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं रसनं घ्राणमेव च अधिष्ठाय मनश्चायां विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्तात्मनवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमपि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामा विश्व च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूतो रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहुं हृदि सन्निविष्टो मतस्मृतिर्ज्ञानमपोहनं च वेदेच्च सर्वैरहमेव वेद्यो वेदान्तकृद्देव विदेव चाहुम् द्राविमौ पुरुषौ लोके क्षरक्षाक्षर एव च क्षर सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमं पुरुषस्तन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्वभिवर्तव्ये ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमम् अतोऽस्मिन् लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेमवसन्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्धा बुद्धिमान् स्यात् कृतकृतश्च भारत ॐ तदस्दितिः श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमनामयोगो पञ्चदशोऽध्यायः।